ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಲಘುಶಬ್ದೇಂದು ಶೇಖರಃ. ಯತ್ತು ಉಪಜೀವ್ಯ ವಿರೋಧಾತ್ ಸಂಧಿಃ ನ ತಥಾ ಹಿ ಕೇಚನ ಕಿಂ ವದಂತಿ ಅಯುನ್ ಇತ್ಯತ್ರ ಅಕಾರ ಇಕಾರಯೋಃ ಸಂಧಿಃ ತದನಂತರಂ ಇಕಾರ ಉಕಾರಯೋಃ ಸಂಧಿಃ ತತ್ರ किमर्थं संधिः न भवति इत्यत्र पूर्वत्र किम् उक्तं संहितायाः अविवक्षया संहिताकार्यं न संहिताकार्यं न भवति. संहिता नाम संधिः. संधिः न भवति इति तावत् उभयोः अपि इष्टमेव. किमर्थं न भवति इति पृष्टे हेतुः कः इति पृष्टे अविवक्षा हेतुः. विवक्षा नास्ति अतः संधिः नास्ति इति नागेशैः उक्तं, नागेशभट्टैः उक्तम्. अन्ये केचन किं वदन्ति उपजीव्य विरोधः मास्तु इति वैयाकरणानां काचन परिभाषा अस्ति. तत्र सन्निपातलक्षणः विधिः अनिमित्तं तद्विघातस्य इति अस्ति. कश्चन विधिः अस्ति, तस्य विधेः सिद्ध्यर्थं तस्य विधेः प्रवृत्तये सः विधिः स्वप्रवृत्तये अन्यत् किञ्चित् अपेक्षते. अन्यत् किञ्चित् कथं विद्यते इति पृष्टे द्वयोः मध्ये विद्यमान संयोगं निमित्तीकृत्य एव अयं विधिः प्रवर्तते. सन्निपातः द्वयोः समागमः, सन्निपातः द्वयोः सन्निधिः, द्वयोः मध्ये द्वयोः इत्युक्ते प्रकृतिप्रत्यययोः भवितुमर्हति, उभयोः वर्णयोः भवितुमर्हति. एवञ्च उभयोर्मध्ये यः सन्निपातः सम्बन्धः विद्यते तं सम्बन्धं निमित्तीकृत्य यदि अन्यः कश्चन विधिः प्रवर्तते तं सम्बन्धं निमित्तीकृत्य एव अन्यः कश्चन विधिः प्रवर्तितुं शक्नोति. तादृशस्थले स एव विधिः तयोर्मध्ये विद्यमान संयोगस्य सम्बन्धस्य विघटकः न भवेत्. सन्निपातलक्षणः विधिः, सन्निपातः द्वयोः सम्बन्धः, तदेव लक्षणं निमित्तं यस्य विधेः सः सन्निपातलक्षणः विधिः अनिमित्तं निमित्तं न भवति. तद्विघातस्य इत्युक्ते द्वयोर्मध्ये विद्यमानसम्बन्धस्य विघातकः विघातं प्रति निमित्तं न भवति. किमर्थम् इत्युक्ते उपजीव्यविरोधः. किमर्थम् इयं परिभाषा एवं रीत्या किमर्थम् इयं परिभाषा अर्थं प्रतिपादयति इति पृष्टे उपजीव्यस्य विरोधः न न्याय्यः इति लोके प्रथा विद्यते. उपजीव्यः इत्युक्ते यः आश्रीयते सः उपजीव्यः इति उच्यते. अथवा यः आश्रीयते तस्य आश्रयः इति नाम. आश्रयः उपजीव्यः. यः उपजीवकः विद्यते सः आश्रयी. उपजीवकः आश्रयी, उपजीव्यः आश्रयः. कञ्चन आश्रयं निमित्तीकृत्य यदि कश्चन आश्रयी स्वसत्तां प्रतिपादयति, स्वसन्निधिं प्रतिपादयति, सम्पादयति, तर्हि तादृशः आश्रयी उपजीवकः उपजीव्यस्य विरोधं न करोति. आश्रयस्य विरोधः आश्रयस्य विरुद्धः विरोधी न भवति. उपजीव्यविरोधः. अयून् इत्यत्र किमर्थम् अकार इकारयोः एकं स्वीकुर्मः. अकार इकारयोः संधिः न इति पृष्टे विवक्षा नास्ति इति ग्रन्थकर्तुः अभिप्रायः. अन्ये केचन किं वदन्ति उपजीव्यविरोधः मास्तु इति कारणात् संधिः न इत्युक्ते यदि संधिः अत्र क्रियते तर्हि
उपजीव्ययोः मध्ये उपजीव्ययोः इत्युक्ते अकार इकारयोः मध्ये यः सम्बन्धः विद्यते तादृशसम्बन्धस्य विघटकः भवति गुणः इत्युक्ते गुणः इति यः विद्यते सः आ इ इति एतादृश सन्धिरहित वर्णानाम् अनुपूर्वी विद्यते वर्णानां वर्णयोः वा अनुपूर्वी विद्यते किल ताम् अनुपूर्वीं निमित्तीकृत्य एव गुणः प्रवर्तते अतः गुणः उपजीवकः आ इ इति एतादृश सन्धिरहित वर्णद्वय सन्धिः संयोगः विद्यते किल स एव उपजीव्यः कथम् उपजीव्यः कथम् इति पृष्टे वदति पश्यतु अयुन् इति एवम् एकं सूत्रं स्यात् अयुन् इति अयुन् ऋलुक् एवं रीत्या यदि पृथक् पृथक् सूत्रं स्यात् तदानीमेव प्रत्याहारः कश्चन सिद्ध्यति कः प्रत्याहारः प्रकृते गुणानुगुणं गुणः इति विद्यते किल तदनुरोधेन एकं प्रत्याहारं पश्यतु आद्गुणः इत्यत्र गुणः विधीयते गुणः नाम कः इति प्रश्नः भवति गुणः नाम अदेङ्गुणः इति सूत्रे अत् इति अयं शब्दः अयुन् इत्यत्र विद्यमानम् अकारं निर्दिशति एङ् इत्यत्र एङ् इति अयं प्रत्याहारः एवोङ् इत्यत्र एवोङ् इति त्रिषु वर्णेषु सत्सु एव एङ् इति सिद्ध्यति यदि अन्यथा चिन्तयतु यदि अयुन् इत्यत्र अकार इकारयोः गुणः क्रियेत तर्हि ये इत्येव स्यात् ये उन् इत्यत्र एकारस्य अयादेशे अयुन् इति स्यात् तर्हि अकारः इति कश्चन न सिद्ध्यति तर्हि अदेङ्गुणः इत्यत्र अत् इति निर्देशेन कस्य वा ग्रहणं सम्भवति एङ् इत्यत्रापि एवमेव कथा एवोङ् इत्यत्र एकार ओकारयोः यदि सन्धिः तर्हि अयोङ् इति भवति तर्हि एङ् इति प्रत्याहारः एव न सिद्ध्यति एवञ्च पृथक् पृथक् निर्देशे कृते एव अनयोः पृथक् पृथक् उच्चारणे इत्युक्ते सन्धिरहित उच्चारणे सिद्धे एव अदेङ् इति संज्ञासूत्रं सिद्ध्यति अदेङ् इति संज्ञासूत्रे सिद्धे एव गुणशब्देन अकार एकार ओकाराः वाच्याः इति सिद्ध्यति गुणशब्देन एतेषां वाच्यत्वे सिद्धे एव आद्गुणः इत्यत्र अकारस्य उत्तरत्र विद्यमानस्य अचः च स्थाने अकाररूपः गुणः भवति एकाररूपः गुणः भवति ओकाररूपः गुणः भवति इति अर्थः सिद्ध्यति प्रकृते त्वया कीदृशप्रश्नः कृतः अकार इकारयोः स्थाने आद्गुणः इति एकारः भवतु इति अयम् एकारः केन सिद्ध्यति अदेङ्गुणः इति सूत्रे अदेङ्गुणः इति गुणः सूत्रघटक गुणपदं कथं सिद्ध्यति आद्गुणः इत्यत्र शिव मात् सोल्टा अत्र गुणः केन भवति आद्गुणः इत्यनेन आद्गुणः इत्यत्र आद्गुणसूत्रघटकगुणपदं कथं सिद्ध्यति अदेङ्गुणः इत्यत्र अदेङ्गुणः इति गुणः इति विधेयः तत्र अदेङ् इति निर्देशः कस्य एवो इत्यनयोः सः निर्देशः कथं संगच्छते पृथक् पृथक् सन्धिरहित उच्चारणे सिद्धे एव एवञ्च प्रकृते अकार इकारयोः यः गुणः प्राप्तः सः गुणः यदि प्रवर्तेत सः गुणः एव विधिः यदि प्रवर्तेत तर्हि अकार इकारयोः मध्ये विद्यमान सन्निकर्षस्य सः विघटकः भवति गुणे प्रवृत्ते ये इति सिद्ध्यति वस्तुतः तयोर्मध्ये यादृशः सन्निवेशः सन्धिरहितसन्निवेशः तं सन्निवेशमेव परम्परया निमित्तीकृते अयं विधिः प्रवृत्तः एवञ्च अयं परम्परया तयोः उपजीवकः तौ तावत् उपजीव्यौ अथवा अकार इकारयोः मध्ये
यः सम्बन्धः विद्यते कः सम्बन्धः सन्धिरहितः सन्निकृष्टः सम्बन्धः विद्यते किल सः सम्बन्धः नष्टः भवति एवञ्च उपजीव्यविरोधात् तत्र सन्धिः न इति केचन वदन्ति अवगतं यत्तु उपजीव्यविरोधात् सन्धिः न तथा हि अजादिसंज्ञाग्रहकाले अच् इत्यादि संज्ञाग्रहकाल कथम आदिरन्तेन सहेता इति सूत्रेणेव अच् इति संज्ञा गृह्यते संज्ञाग्रहकाले आद्गुणः इत्यादीनाम् अनिष्पत्त्या मया तावत् अन्यथा वर्णितम् अत्र ग्रन्थपङ्क्तिरीत्या अन्यथा तथैव स्वीकुरु सः किं वदति तत्र अजादिसंज्ञाग्रहः अच् इति काचन संज्ञा तस्याः संज्ञायाः एते संज्ञिनः इति शब्दार्थयोर्मध्ये शक्तिग्रहकालः अच् इति शब्दः आ इ उ ऋ लृ ए ओ ऐ औ इति एते वाच्याः इति तयोर्मध्ये सम्बन्धः अस्ति इति ग्रहणं तस्य ग्रहणं कथं भवति आदिरन्तेन सहेता इत्यत्र एव भवति अजादिसंज्ञाग्रहकाले तस्मिन् समये किं नास्ति आद्गुणः इति सूत्रं नागतं किं कारणम् आद्गुणः इति सूत्रघटक किं सूत्र अवर्णात् अचि परे अचि अपेक्षते किञ्च तत्सूत्रं पृथक् पश्चादेव आगच्छति षष्ठाध्याये एव आद्गुणः अष्टाध्यायी क्रमम् आधारीकृत्य यदि पश्यामः तदानीमपि तत्सूत्रम् अन्ते एव आगच्छति किञ्च सः पाठक्रमः एव मास्तु पाठक्रमापेक्षा एव मास्तु आद्गुणः इति कथनार्थम् आत् नाम किम् इति ज्ञानम् अपेक्षते आत् इत्युक्ते तपरकरणं वा किं वा तदनन्तरं तावत् अवर्णात् अचि परे अच् नाम कः इत्येवञ्च तादृशप्रत्याहाररूपसंज्ञाज्ञानं तत्संज्ञानं च अपेक्षते एवञ्च आद्गुणः इत्यादीनाम् अनिष्पत्त्या तानि सूत्राणि अनिष्पन्नानां सूत्राणां प्रवृत्तिः न भवति तदप्रवृत्तौ तेषां प्रवृत्तिः नास्ति अविकृतरूप अकारादिषु आ इ उ इत्यत्र अकारः अविकृतः विकारं न प्राप्तः अविकृतरूप अकारादिषु अकारोऽपि न विकृतः इकारोऽपि न विकृतः उकारोऽपि न विकृतः अकारादिषु गृहीत अजादिपदशक्तिः तत्र अजादिपदशक्तिः तेषु अस्ति कथं पश्यतु कथमिति अहं विवृणोमि पश्यतु अस्माकं पाठनक्रमः तावत् अन्यथा विद्यते आरम्भकाले शिशूनां पाठनार्थं कश्चन प्रकारः वयं किं वदामः अच् आदिरन्तेन सहेता इति सूत्रेण प्रत्याहारः कथं कर्तव्यः तस्मिन् दिने एव मया उक्तं तादृशशैली तत्र नास्ति परन्तु इयमेव शैली आद्रियते शीघ्रं तावत् शिशूनां बोधाय भवति इदानीम् आदिरन्तेन अन्ते इत् स्यात् यः कश्चन अन्त्यः अपि स्यात् इत् च स्यात् आदिः कश्चन स्यात् द्वयोः मेलनं भवति मध्यगानां ग्रहणं भवति इत्येवं वयम् अच् इति वदामः आ इ उ इति वदामः किल अत्र एकः अंशः अवधेयः आदिरन्तेन सहेता किं निर्दिशति इत्युक्ते माहेश्वरसूत्राणि एव हस्ते संस्पृश्य निर्दिशति अन्यत्र लोके विद्यमान अकारादि विषये चिन्ता एव न तस्य सूत्रस्य अयूनृलिक् एवोङ् अयोच् इति विद्यते किल तत्सूत्रं हस्तेन संस्पृश्य अत्र आदिः यः विद्यते अत्र अन्त्यः यः विद्यते सः आदिः अन्तेन सहितः यदा भवति कदा भवति माहेश्वरसूत्रेषु एकम् उदाहरणम् आदिरन्तेन सहिता इति सूत्रे उक्ते तस्य प्रवृत्तये किम् अकस्सवर्णे दीर्घः अथवा किम् अचि इको यणचि इति एकं सूत्रम् उदाहृत्य तत्र अचि इति विद्यते वा आम् तस्य अर्थः ज्ञेयः किल आम् तत्र आदिः तत्र अकारः अच् इत्यत्र आदिः अकारः विद्यते किल आम् सः माहेश्वरसूत्रे आदिः विद्यते वा आम् आदिः एवञ्च स एव आदिः अत्र आ इति गृहीतः अन्त्येन
माहेश्वरसूत्रेषु अन्त्यः कश्चन इत्संज्ञकः अस्ति वा एते सर्वेपि सन्ति एतेषु कः तत्र निर्दिष्टः चकारः अन्त्यश्च अस्ति इत्संज्ञकः चेत् एवञ्च तेन इत्संज्ञकेन चकारेण सह यदि आदिः उच्चार्यमाणः कुत्र उच्चार्यमाणः इको एणचि इत्यत्र उच्चार्यमाणः उच्चरितः किं करोति मध्यगानाम् इत्युक्ते अयुन् इत्यत्र अकारात् अकारस्य चकारस्य च मध्ये गतानां स्वस्य अकारस्य च संज्ञा स्यात् इत्युक्ते एवं तत्र इदं लक्षणं विद्यते किल आदिरन्तेन सहिता अस्य लक्षणस्य अर्थकथनवेलायाम् अस्माभिः सूत्रद्वयमपि आदाय अर्थः वर्णनीयः वयं किं कुर्मः इको एनचि इत्यस्य आदिरन्तेन स इत्यस्य सम्बन्धः एव नास्ति इतिवत् वयं विचिन्त्य वदामः एवं यदि वदामः तर्हि इतोपि स्पष्टता स्यात् तर्हि अत्र पश्यतु आदिरन्तेन सहिता इति सूत्रेण एवञ्च इदम् इको एनचि इत्यत्र विद्यमान अच् किम् अच् इति शब्दः विद्यते किल पदं विद्यते किल तत् किं करोति आ इ ऊ ऋ ल ए ओ ऐ औ एतान् वाच्यान् बोधयति सः अच् शब्दः यदि अच् शब्दस्य वाच्यार्थाः एते नव इति सिद्ध्येत् तर्हि तेषां मध्ये परस्परं सन्धिः न स्यात् यदि ज्ञातुं शक्नोति तद्वदति पश्यतु अजादिसंज्ञाग्रहकालः नाम कः आदिरन्तेन सहिता इति सूत्रस्य पाठनकालः आद्गुणः इत्यादीनाम् अनिष्पत्त्या अनेन सूत्रेण यदा शिष्यः पाठ्यते तदानीम् आद्गुणः इति सूत्रं नागतं तत्सूत्रं प्रति शिष्यः किमपि न जानाति इत्यादीनाम् अनिष्पत्त्या तद् अप्रवृत्तौ एवञ्च आद्गुणः इति सूत्रस्य माहेश्वरसूत्रेषु न प्रवृत्तिः अविकृतरूप अकारादिषु अकारादयः यदि अविकृताः भवेयुः तर्हि तादृश अविकृत अकारादिषु एव इको एनचि इत्यादिषु दृष्टस्य अचः शक्तिः इति वक्तुं शक्यते अकारादिषु गृहीत अजादिपदशक्तिः पश्चात् अच् प्रत्याहारे ज्ञाते अच् प्रत्याहारे ज्ञाते उपेन्द्रः इव अच् प्रत्याहारं जानाति कुत्र इको एनचि इत्यत्र न केवलम् इको एनचि आद्गुणः इत्यत्रापि अच् प्रत्याहारः नाम कः तस्य अर्थाः के इति ज्ञाते उपेन्द्रः किल उपेन्द्रः इत्यत्र यथा वा गुणं कृतवान् तद्वत् अत्रापि तत् प्रवृत्तौ अत्रापि इत्युक्ते अयुन् इत्यत्रापि यदि प्रवर्तेत तर्हि विरुध्येत कथं मया प्रथमम् उक्तं गुणः कुत्र प्रवृत्तः उपेन्द्रः इत्यत्र प्रवृत्तः केन सूत्रेण गुणविधिः आद्गुणः इति सूत्रं तेन आद्गुणः इति सूत्रे किं पदम् अस्ति अचि इति पदम् अस्ति अचि इति इको एनचि इत्यत्र यथा वा अचि इति पदं तद्वत् आद्गुणः इत्यत्रापि तदेव पदं तत्र अनुवर्तते अचि इति पदं तस्य पदस्य तावत् कुत्र शक्तिः इति चेत् तत् शक्तिग्रहार्थम् आदिरन्तेन सहिता इति सूत्रम् अपेक्षते आदिरन्तेन सहिता इति सूत्रेण अच् इत्यस्य अच् इति संज्ञा तस्य संज्ञिनः एते इति बोधनसमये तत्र तावत् किं नास्ति सन्धिः नास्ति किमर्थं सन्धिः नास्ति तत्सूत्रं तस्मिन् काले न जानाति सः एव तस्मिन् काले न जानाति एवञ्च अविकृत अकारादिषु अच् इत्यस्य शक्तिः अस्ति इति ज्ञातवान् किल एवञ्च ज्ञातशक्तिः अच् विद्यते किल सः अच् आद्गुणः इत्यत्र गुणस्य यदि उपकरोति गुणः नाम विधिः गुणप्रवृत्तये यदि उपकरोति तर्हि किं सिद्ध्यति हे अच् अच् प्रति लोकः किं पृच्छ्यते हे अच् गुणं प्रति निमित्तं भवति किल भवान् आम् गुणः कीदृशः इति जानाति वा पश्यतु तव सिद्धिः तव इत्युक्ते अच् इत्यस्य सिद्धिः कथं भवति आ इ उ
इति अविकृत अकारादीन् आश्रित्य एव तव सिद्धिः भवति। एवञ्च आ इ उ इत्यादिषु परस्परं यः सम्बन्धः अविकृतरूपः सम्बन्धः तं सम्बन्धं निमित्तीकृत्य एव अच् इति त्वं जातोऽसि। त्वम् इदानीं गुणं प्रति उपकुरुषे। गुणः कीदृशः? यादृशसन्निवेशं निमित्तीकृत्य त्वं प्रवृत्तः तस्य सन्निवेशस्य विघटकः भवति। त्वं तावत् साक्षात् तस्य सन्निकर्षस्य विरोधी नास्ति। यः तस्य सन्निकर्षस्य विघटकः तस्य उपकारकः असि त्वं। एवञ्च यः उपजीवकः सः साक्षादपि उपजीव्यस्य विरोधं न कुर्यात्, परम्परया अपि न कुर्यात्। पश्यतु, तां परिभाषां पुनः वाचयामि अहं। सन्निपातलक्षणः, सन्निपातः द्वयोः सम्बन्धः। अत्र तावत् बहूनां सम्बन्धः। कः सम्बन्धः? अविकृतत्वरूपसम्बन्धः। परस्परनिमित्तक विकाराभावाश्रयवत्वं சொல்லாம அப்படி பரஸ்பர நிமித்தக इत्युक्ते उत्तरत्र विद्यमानं विकारं निमित्तीकृत्य गुणः प्रवर्तते, पूर्वत्र एकारः प्रवर्तते, पूर्वत्र विद्यमानम् अकारं च निमित्तीकृत्य गुणः प्रवर्तते। एवञ्च परस्परनिमित्तकः यः विकारः तादृशविकारस्य आश्रयाभाववत्वं वर्णयोः अस्ति। तदेव उभयोर्मध्ये विद्यमानसम्बन्धः சொல்லிக்கோ நாம நான்। ஏவஞ்ச தாதிருஷ சம்பந்தம் என்ன காரணம்? நீங்கள் ரெண்டு பேரும் சண்டை போட்டுன்னு ஒன்றா சேராமல் இருக்கிறதாண்டா நான் சௌக்கியமாக இருக்கேன்றான் அவன். நீங்கள் ரெண்டு பேரும் ஒன்றும் சேரக்கூடாது, சண்டை போட்டுன்னு ஒன்றும் சேராமல் தனித்தனியாக இருந்தாலும் எனக்கு சௌக்கியன்றான் அவன். அது மாதிரி இது எப்படி இருக்கு? நீ என்ன பண்ண? ஆத்குணः इति सूत्रे यदि अयम् अच् यदि गुणः प्रवर्तेत तर्हि किं स्यात्? गुणप्रवृत्तये अच् निमित्तं भवति। गुणप्रवृत्त्यनन्तरं किं भवति? उपेन्द्रः इत्यादाविव तत्रापि सन्ध्यभावः न स्यात्, सन्धिः स्यात्। एवञ्च पुरुषदा सन्निपातः द्वयोः सम्बन्धः लक्षणः। सन्निपातं लक्षणं निमित्तत्वेन आश्रित्य यः विधिः विद्यते, सन्निपातलक्षणः विधिः कः इत्युक्ते अच् लक्षणः विधिः। अनिमित्तं तद्विघातस्य, तयोः यः सन्निपातः तस्य सन्निपातस्य यः विघातः नाम विघातकः कः गुणः, तस्य अयं निमित्तं न भवति। ಅದಕ್ಕೆ ವಾಸ್ತವமான ಅರ್ಥ ಸನ್ನಿಪಾತ ಲಕ್ಷಣ ವಿಧಿ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ಅಚ್ ಇತಿ ಸ್ವೀಕ್ರಿಯತಾಂ। ಅಚ್ ಅನಿಮಿತ್ತಂ ತದ್ವಿಘಾತಸ್ಯ ತಥಾ ಹಿ ಅಜಾದಿ ಸಂಜ್ಞಾಗ್ರಹಕಾಲೆ ಇದಂ ಕಿಮರ್ಥಮ್ ಇತ್ಯುಕ್ತೆ पूर्वमेव इत्युक्ते अयून् इत्येव पाठः मास्तु, पठनकाले एव संहितापाठः अस्तु इति यदि कश्चन पृच्छेत् तदानीं तस्मिन् काले आद्गुणः इति सूत्रमेव न प्रवृत्तं। किं कारणम्? आद्गुणः इति यदि सूत्रं प्रवर्तेत तर्हि ततः पूर्वं बहूनि सूत्राणि बहूनां संज्ञासूत्राणाम् अपेक्षा विद्यते किल, तर्हि संज्ञासूत्राणां सिद्धिः स्यात्। संज्ञासूत्रेषु अन्यतमं किम् अस्ति? आदिर्यन्तकसंहिता। एवञ्च तस्मिन् समये कस्मिन् समये अजादिसंज्ञाग्रहकाले आद्गुणः इत्यादीनाम् अनिष्पत्त्या तदप्रवृत्तौ अविकृतरूप अकारादिषु गृहीत अजादिपदशक्तिः पश्चात् अच्प्रत्याहारे जाते उपेन्द्रः इव अत्रापि तत्प्रवृत्तौ विरुध्येत। न हि सन्धिकार्ये कृते अविकृतरूपश्रवणं भवति इति। अवगतं वा? सन्धिकार्ये कृते अविकृतरूपश्रवणं न हि भवति। किमर्थं? तत् कथम् इत्युक्ते मम तावत् तयोः वर्णयोः मध्ये विद्यमान कीदृशसन्निकर्षः अपेक्षते? अविकृतत्वरूपसन्निकर्षः। सन्धिकार्ये कृते अविकृतत्वं तावत् गच्छति किल, तर्हि अवश्यं विरोधः एव इति स्पष्टं। तद् सन्धिकार्ये कृते अविकृतरूपश्रवणं न हि भवति, अतः उपजीव्य विरोधः इति कारणात् न भवति। सम्यगेव वदन्ति इति भाति। तन्न नागेशः इदं तावत् नास्ति, समीचीनं नास्ति, मया यदुक्तम् अविवक्षावशात् इति तदेव समीचीनं। किं वदति सः?
पुनरप् तन्न पुनः अच्पदस्य अर्थान्तरे शक्त्यग्रहेण तद्विरोधाभावात् न च सन्धौ सन्देहः व्याख्यानतो निर्णयसम्भवात्। न इत्तन्न पुनः अच्पदस्य अर्थान्तरे शक्त्यग्रहेण इदानीं सः वादः समीचीनः नास्ति इति अयं वदति। किं कारणमिति वदति, पश्यतु। अयुन् इति प्रथमं निर्दिष्टं विकारः नास्ति, तत्र आद्गुणः तस्मिन् सन्दर्भे आद्गुणः इति सूत्रं न प्रवर्तते इति उक्तं। साधु किमर्थम् इत्युक्ते आद्गुणः इति सूत्रप्रवृत्तये तदर्थं संज्ञासूत्राणि कानिचन अपेक्ष्यन्ते, तानि सूत्राणि न सिद्धानि एतावत्पर्यन्तं, ततः परमेव आद्गुणः इति सूत्रस्य सिद्धिः भवतु। एवञ्च आद्गुणः सूत्रसिद्धेः पूर्वं किं सूत्रम् अदेङ्गुणः इति सूत्रस्य अपेक्षा विद्यते। अदेङ्गुणः इति सूत्रस्य सिद्धेः पूर्वं किं सूत्रम् आदिरन्तेन संहिता इति सूत्रं। सत्यं किं कारणम् आदिरन्तेन संहिता इति सूत्रमेव प्रत्याहारबोधकं प्रत्याहारनिर्वहणम् इति वदामः। भवतु अजादिषु अजादिपदविषये शक्तिग्रह अजादिपदविषये शक्तिबोधकं सूत्रं विधिसूत्रेषु अच् इत्यादीनि यानि पदानि प्रयुक्तानि तेषां पदानां कुत्र कुत्र शक्तिः इति बोधकं तत्सूत्रं शक्तिग्राहकम्। अत एव ग्रहणकशास्त्रम् इति तस्य नाम। तदेव किल अणुदुत्सवर्णस्य च प्रत्ययः इति विद्यते किल। एवञ्च प्रत्याहारबोधकं किमपि लिखन्ति, उपरि दृष्ट्वा अनन्तरं वद। इदानीं त्वया किम् उक्तम्, आदिरन्तेन संहिता इति सूत्रसिद्धिकाले अविकृतरूपाणि सन्ति इति उक्तं किल। एवञ्च अविकृतरूपेषु अकारादिषु अच् अण् इत्यादीनां शक्तिः बोधिता, शक्तिः ज्ञाता। शक्तिग्रह अनन्तरम् अच् इत्युक्ते अकारादीनां ग्रहणम् इति तावत् तव ज्ञानं जातं। पश्यतु, अन्यदेकम् उदाहरामि। इदानीं शैशवकाले प्रयोजकवृद्धः प्रयोज्यवृद्धं प्रति घटमानय इति वदति। प्रयोजकवृद्धेन घटः इति शब्दः प्रयुक्तः, शिशुः स्वीकरोति, जानाति। प्रयोज्यवृद्धेन कम्बुग्रीवादिमान् पदार्थः व्यवहृतः, तदपि जानाति। उभयोर्मध्ये सम्बन्धः अस्ति इति ज्ञातवान्। कालान्तरे सः शिशुः यं घटं प्रयोज्यवृद्धः व्यवहृतवान् तस्य घटस्य नाशकः न भवति वा? अथवा सः घटपदार्थः कालान्तरे नैव नश्यति वा? पदार्थः अपि नश्यति, शब्दोपि नश्यति। पदार्थः नष्टः, शब्दोपि नष्टः इति कारणात् तस्मिन् शिशौ यः शक्तिग्रहः जातः सः नष्टः भवति वा? तद्वत् शक्तिग्रहकाले अच् इत्यस्य आ इ उ ऋ ल इत्येतेषु अविकृतेषु शक्तिः विद्यते इति अयं जानाति। भाविकाले यदि गुणसूत्रेण तत्र गुणः क्रियेत तर्हि किम् अस्य शक्तिग्रहस्य ह्रासः भवति वा? मया तावत् इतः पूर्वम् अकार इकारादिषु अविकृतेषु शक्तिः गृहीता, ते सर्वेपि गताः, गुणेन तावत् निराकृताः। इदानीं
नास्ति सत् किञ्च अस्य अच् इत्यस्य एतेषाम् अच् इत्यादीनां पूर्वकाले तावत् आ इ उ इत्येतेषु अविकृतेषु शक्तिः आसीत् इदानीं तावत् अन्यस्मिन् पदार्थे शक्तिः आगता इति भवति वा तद्वदति पुनः अच्पदस्य अर्थान्तरे शक्ति अग्रहेण शक्तिग्रहः इदानीं प्रथमम् अस्माभिः अच् इत्यस्य एतेषु वर्णेषु नवसु शक्तिः इति इदानीं तावत् तत्र सन्धिः कृतः एवञ्च इतः परं तावत् अच् इत्युक्ते अन्यः अर्थः इति अन्यत्र शक्तिं स्वीकुर्मः नास्ति शक्ति अग्रहेण तद्विरोधाभावात् इत्युक्ते एवं वदति गुणः भवतु नाम गुणेन विकारः भवतु नाम किं सन्निपातलक्षणः विधिः अनिमित्तं तद्विघातस्य इति परिभाषा अनित्या सार्वत्रिकी अनित्या सा एवञ्च तया परिभाषया यदि अत्र गुणः भवति गुणेन अत्र यदि विकृतिः भवति तेन गृहीतायाः शक्तेः ह्रासः नास्ति अतः वदति न च सन्धौ तदनन्तरं तद्विरोधाभावात् इति तथा वदति तदनन्तरं ननु यदि सन्धिः क्रियेत तर्हि सन्देहः स्यात् इदानीं तावत् प्रथमं शक्तिग्रहकाले तावत् आ इ उ इति तदनन्तरं सन्धिः क्रियतां वेल मुडिञ्जोन्न उट्टुर्रान्रा मरि तदनन्तरं सन्धिः भवतु इति चेत् यदि सन्धिः तदानीं संशयः स्यात् अतः सन्धिः मास्तु एवञ्च अस्माकं सदा अविकृतं रूपमेव अस्माभिः रक्षणीयं यदि सन्धिः क्रियते तर्हि संशयः स्यात् एवञ्च संशयनिवृत्ति एवञ्च हेत्वन्तरं वदति संशयनिवृत्तये तत्र सदा सन्धिः मास्तु तथा नास्ति सर्वत्र संशयनिवृत्तये अस्माकम् एका परिभाषा विद्यते व्याख्यानतो विशेषप्रतिः तया परिभाषया व्याख्यां लिखामः ये उन् अयुन् इति सूत्रमस्तु व्याख्याता तत्र तावत् सर्वत्र एवं व्याख्यान्ति किल बहुत्र एवं स वदन्ति किल इदानीं पश्यतु यस्य यस्येति च किं तत् इकारस्य अकारस्य इति किल वदति यस्येति च इति तत्र यच्छब्दस्य तावत् षष्ठ्यन्तं पुल्लिङ्गरूपं तद्विद्यते तथा नास्ति किल एवम् अत्रापि किम् अयुन् इति वस्तु अयुन् इति अकार इकार उकाराणां सन्धिः इति व्याख्या भवतु एवञ्च इदं न अविवक्षा इत्येव समीचीनम् इति वदति व्याख्यानतो निर्णयसम्भवात् तदनन्तरं ननु चतुर्दशसूत्र्याम् अक्षरसमाम्नाय इति व्यवहारानुपपत्तिः आम्नाय समाम्नाय शब्दयोः वेदे एव प्रसिद्धेः इत्यतः अन्यः प्रश्नः इदानीम् अक्षरसमाम्नायः इति महाभाष्ये अस्ति सोऽयम् अक्षरसमाम्नायः फलितः पुष्पितः चन्द्रतारकवत् इति एवम् आगच्छति महाभाष्ये चतुर्दशसूत्री विद्यते चतुर्दशसूत्र्याम् अक्षरसमाम्नायः आम्नायः इति व्यवहारः न उपपद्यते आम्नायः समाम्नायः इति अयं शब्दः वेदपरः एव एवञ्च सः शब्दः माहेश्वरसूत्रपरत्वेन न प्रयोक्तव्यः इति आक्षेपः चतुर्दशसूत्र्याम् अक्षरसमाम्नाय इति व्यवहारानुपपत्तिः आम्नाय समाम्नाय शब्दयोः वेदे एव प्रसिद्धेः इति आक्षेपः अतः आह तस्य आक्षेपस्य निराकरणाय वदति माहेश्वराणि सूत्राणि इत्युक्ते महेश्वरात् आगतानि इति कारणात् एतानि वेदतुल्यानि एव अतः समाम्नाय शब्दः उचितः महेश्वरात् आगतानि इत्यर्थः आगतानि इत्युक्ते किम् आ इति एकैकः वर्णः नटनं कृत्वा आगच्छति वा इत्युक्ते लब्धानि महेश्वरप्रसादलब्धानि इति फलितं लब्धानि इति शब्दस्य ज्ञातानि इत्यर्थः एवञ्च एवमानुपूर्विका श्रुतिरेवैषा एवञ्च यतः महेश्वरात् आगतानि इति उक्तं समाम्नाय शब्दोपि प्रयुक्तः आम्नाय शब्दोपि प्रयुक्तः तेन आम्नाये यः व्यवहारः तये स एव व्यवहारः अत्रापि सूत्रे येष्वपि सूत्रेषु आम्नाये कः व्यवहारः यादृश आनुपूर्व्या वेदः पठितः तस्याम् आनुपूर्व्यां कोऽपि
व्यत्ययः न स्यात् अत्रापि आ इत्युक्ते आ एव इ इत्युक्ते इ एव सन्धिः नास्ति इति तदपि फलितम् इदमपि नास्ति किमर्थं विकारः नास्ति आम्नायत्वात् इत्यपि एकः हेतुः एवञ्च एवम् आनुपूर्विका श्रुतिरेव एषा श्रुतौ इति सन्धिः नास्ति तत्प्रसादात् पाणिनिना लब्धा कस्य प्रसादात् महेश्वर प्रसादात् पाणिनिना लब्धा एषा श्रुतिमूलकत्वादस्यैव वेदाङ्गत्वम् अत्र प्रमाणम् श्रुतिमूलकत्वात् अस्यैव वेदाङ्गत्वम् एवञ्च अस्यैव इत्युक्ते पाणिनिकृतव्याकरणमेव वेदस्य अङ्गं किं कारणं श्रुतिं प्रमाणत्वेन मूलत्वेन आश्रित्य एव पाणिनिप्रणीतव्याकरणम् आगतं का श्रुतिः अयून् इत्यादयः श्रुतयः किमर्थं श्रुतयः अनुपूर्वी व्यत्यासः न कर्तव्यः किञ्च महेश्वरात् आगतानि उभयमपि महेश्वरात् आगतानि अतः आम्नायः आम्नायेषु किं व्यत्यासः न कर्तव्यः एवञ्च आम्नायमूलकत्वात् वेदमूलकत्वात् वेदाङ्गत्वं कस्य अस्यैव अन्येषां नास्ति वेदाङ्गत्वं नास्ति अन्यानि बहूनि व्याकरणानि सन्ति किल व्याकरणानि नवव्याकरणानि अन्यथा तेषामपि अङ्गत्वं विद्यते तेषामपि अङ्गत्वं विद्यते आम् स्वभिन्न पाणिनीयव्याकरणभिन्न पाणिनीयव्याकरणसदृश इतरव्याकरणानां व्यावृत्तिः अत्र प्रमाणम् येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् इति शिक्षावचनम् येन अक्षरसमाम्नायं महेश्वरात् अधिगम्य इत्युक्ते महेश्वरात् प्राप्तमिति ज्ञायते तदाधारीकृत्य एव कृत्स्नं व्याकरणम् इत्यपि ज्ञायते लण् सूत्रे नकारविषय आचार्यप्रवृत्तिः ज्ञापयति व्याख्यानतः इति इत्यादौ आचार्यपदेन महेश्वरः इति उच्यते अस्माभिः पाठनकाले कदापि एवं न उच्यते वयं किं वदामः अयून् इत्यत्र नकारः विद्यते लन् इत्यत्र शिष्यस्यापि मनसि संशयः स्यात् कथं वा अस्य धूर्तस्य अध्यापकस्य निकटे अहं प्रष्टुम् इच्छामि इति शिष्यः स्वमनसि एव सर्वं स्थापयेत् आचार्यः प्रथमं तावत् अयून् ऋलुक् महेश्वरात् आगतानि इति वदति कक्ष्यान्तरे किं वदति आचार्यः अयून् इत्यत्रापि नकारः लन् इत्यत्रापि नकारः किमर्थम् अयं वारद्वयं नकारम् उपदिष्टवान् इति चेत् तस्य प्रयोजनम् इति बहुधा अस्माभिः प्रौढमनोरमायाम् उच्यते शिष्यस्य ननु पाणिनिः किं वा अत्र कर्तुं शक्नुयात् महेश्वरात् आगतानि एतानि सूत्राणि महेश्वरः स्वयं द्विवारं नकारम् उपदिष्टवान् तर्हि यदि दोषः तर्हि महेश्वरस्य दोषः यदि गुणः तर्हि महेश्वरस्य एव गुणः वयं किमर्थम् आचार्यः नकारद्वयम् उपदिदेश ஒரு இடத்துல அவர் சொல்லித்தரல இவர் என்னடா அப்படி சரி ஏதோ சொல்கிறார் போங்கன்னு ஒரு மாதிரி மனசில் மென்று முழுங்கி பையனும் போயிடுவான் அவர் நாகேஸ்வரர் சொல்கிறாரு किमर्थम् आचार्येण इत्यत्र आचार्यपदेन महेश्वरः स्वीक्रियते किमर्थम् आचार्येण नकारद्वयम् उपदिष्टम् इत्युक्ते आचार्यं न पाणिनिः महेश्वरः एवञ्च महेश्वरः एतादृशरीत्या पाणिनीयव्याकरणस्य प्रणयनं भवतु इति विचिन्त्य एव नकारद्वयम् उपदिष्टवान् सर्वं तत्सर्वं ग्राह्यं संशयः सर्वत्र नकारः अन्य इत्युक्ते कः पूर्वनकारः इन् इत्युक्ते अयं सर्वोऽपि क्रमः केन उपदिष्टः केन अनुगृहीतः महेश्वरेण लन् सूत्रे नकारविषय आचार्यप्रवृत्तिः ज्ञापयति व्याख्यानतः इति भाष्यवचनम् इत्यादौ आचार्यपदेन महेश्वरः अनुबन्धाश्च महेश्वरकृताः एव इति अनुपदं वयं किमर्थम् आचार्यः आदौ नकारमुपदिदेश किमर्थं ककारमुपदिदेश इति वदामः वयं क्रमः सर्वत्र इयं सर्वमपि इदं सर्वमपि कस्य लीला महेश्वरस्य लीला एवञ्च अनुबन्धाश्च महेश्वरकृताः एव इति अनुपदं स्फुटी भवति
ஞமங்கணனம் இत्यत्र मकार प्रत्याख्यानपर भाष्यं तु किम् अदृष्टार्थमेव तदुच्चारणम् उत दृष्टार्थमपि इत्येवं विचारपरम् अन्यः विषयः ञमगणनम् इति विद्यते किल ञमगणनम् इत्यत्र मकारः मास्तु कुत्रापि ञम मकारस्य कुत्रापि उपयोगः एव नास्ति बहुवारं भाष्यकारः विचिन्त्य तत्र मकारस्य पश्यतु माहेश्वरसूत्राणाम् उपदेशः किमर्थः प्रत्याहारः किमर्थः वर्णानां ग्रहणार्थः एवञ्च ञमगणनम् इत्यत्र मकारः उपदिष्टः किमर्थं मकारस्य ग्रहणं स्यात् इति मकारेण कोऽपि प्रयोजनमेव नास्ति इत्युक्ते किमर्थं मकारस्य तत्र उपदेशः ञमगणनं झभन्यम् इति एवं रीत्या तस्य प्रत्याख्यानं कृतम् इदानीं पृच्छति यदि महेश्वरेण शिवेन एवम् उपदिष्टं तर्हि तस्य प्रत्याख्यानं कर्तुं भाष्यकारः कथं शक्नोति तर्हि शिवस्य वचनं किं प्रत्याख्याति वा इति चेत् वदति न प्रत्याख्यानम् इति व्यवहारस्य इदं तात्पर्यं तत्र मकारस्य उपदेशेन उपदिष्टस्य मकारस्य पारायणकरणेन अदृष्टं पुण्यमेव भवति वा अथवा अतिरिक्ततया व्याकरणे तेन उपयोगः भवति वा यदि व्याकरणे उपयोगः भवति तर्हि तदस्तु तर्हि व्याकरणे उपयोगः नास्ति तर्हि प्रत्याख्यानम् अस्तु प्रत्याख्यानस्य कुत्र तात्पर्यम् उपदिष्टस्य मकारस्य तत्र पतञ्जलिः तावत् प्रत्याख्यानं कृतवान् अतः इतः परं तावत् मकार उच्चारणं अहं न करोमि इत्युक्ते तस्य पुण्यं न भवति अवगतं वा बहूनि सूत्राणि प्रत्याख्यातानि प्रत्याख्यातानां सूत्राणां यदि पारायणे नोच्चारणं तर्हि पुण्यप्राप्तिः न भवति इति सर्वे वदन्ति तर्हि किमर्थं प्रत्याख्यानम् इत्युक्ते केवलं तैः सूत्रैः पुण्यमेव भवति पुण्यातिरिक्तं दृष्टं फलं नास्ति इति तत् स्मारयितुमेव अवगतम् तस्मिन् दिनेपि उक्तवान् पारायणे उपयोगः प्रत्याख्यानं कृतं तथापि अदिष्टं फलमस्ति पारायणात् कुत्र उक्तम् सभायां सत्यं ञमगणनम् इत्यत्र मकार प्रत्याख्यानपरभाष्यं तु किम् अदृष्टार्थमेव तदुच्चारणम् उत दृष्टार्थमपि इत्येवं विचारपरं सर्वत्र प्रत्याख्यानम् एवं परमेव सर्वत्र एवमेव अन्यथा अंगानामपि पारायणे धर्मश्रवणेन अन्यथा किं भवति यथा वा मूलभूतस्य अंगिनः वेदस्य पारायणेन धर्मः भवति तथा अंगपारायणेन अपि धर्मः भवति इति अस्ति वाक्यम् यदि कश्चन ऋषिः आगत्य एतत् सूत्रं मास्तु अन्यः एतत् सूत्रं मास्तु इति तावत् बहूनि सूत्राणि प्रत्याख्याति तदानीं किं भवति अङ्गवैकल्यं स्यात् तर्हि अङ्गस्य पारायणेन धर्मः इति तावत् न सिद्ध्यति ह्यः तावत् 100% धर्मः आगतः अद्य तावत् सूत्रद्वयं खण्डितम् अतः 98% एव धर्मः इत्येवं रीत्या विचारः स्यात् अतः तन्मास्तु अथ अन्यथा अंगानामपि पारायणेन धर्मश्रवणात् तत्र तत्र पाणिनिन्यासप्रत्याख्यानस्याप्यसङ्गतिः स्यात् तत्र तत्र पाणिनिन्यासप्रत्याख्यानम् अपि असङ्गतं स्यात् तदुक्तम् इकोयनचीति सूत्रे सामर्थ्य तद्वदति सामर्थ्ययोगात् न हि किञ्चिदत्र पश्यामि शास्त्रे यदनर्थकं स्यात् सामर्थ्ययोगात् बहुधा मम सामर्थ्यं प्रयुज्य पश्यामि अत्र पाणिनिसूत्रे अनर्थकं किमपि न पश्यामि अहं मम सामर्थ्यं प्रयुज्य किमपि अनर्थकम् अस्ति वा तदपि अन्ते किं वदति यदि किञ्चित् प्रत्याख्याति भाष्यकारः तदपि किं वदति ननु यदि तत्पदं नास्ति तर्हि अर्थबोधः भवेत् विलम्बेन भवेत् यदि तत्पदं स्यात् तर्हि सुलभतया शीघ्रम् अर्थबोधः एवञ्च व्यर्थम् इति नास्ति शीघ्रम् अर्थबोधः फलम् इत्येवमेव वदति सामर्थ्ययोगात् न हि किञ्चिदत्र पश्यामि शास्त्रे यदनर्थकं स्यात् इति किञ्चित् दृष्टादृष्टार्थवत्
किञ्चित् शुद्धादृष्टार्थवत् सर्वथा अनर्थकं न किञ्चित् इति तदर्थः। इत्युक्ते मया यदि प्रत्याख्यातं तत् शुद्ध अदृष्टार्थवत् अदृष्टार्थमेव तत् मया यद् प्रत्याख्यातं तत् अदृष्टार्थमेव मया यत् न प्रत्याख्यातं तत् दृष्टादृष्टार्थवत् तत् अदृष्टार्थमपि भवति दृष्टार्थमपि भवति। सर्वथा अनर्थकम् इति किञ्चित् न इत्युक्ते यत् मया प्रत्याख्यातम् अनर्थकम् इत्युक्ते धर्मरूपार्थाय तत् उपकरोति एव। अवगतं वा? इति तद्विद्यते किल सामर्थ्ययोगा न हि किञ्चित् तस्य अर्थः वृद्धिसूत्रस्थे वर्णेनाप्यनर्थकेन न भवितव्यमिति भाष्यग्रन्थे अनर्थकत्वं बोध्यार्थराहित्यरूपमिति न निष्प्रयोजनत्वरूप अनर्थकेन तत्र तत्र प्रत्याख्यानभाष्य असङ्गतिः। तदेव सर्वत्र अनर्थकम् इत्यत्र अर्थशब्दस्य अयम् अर्थः विशिष्य बोध्यार्थः कोऽपि नास्ति, परन्तु अर्थशब्देन अनर्थक इत्यत्र अर्थशब्देन बोध्यार्थः नास्ति इत्येव अर्थः। परन्तु सर्वत्र कीदृशः अर्थः सम्भवति? पुण्यरूपार्थः प्रयोजनं सम्भवत्येव। अर्थशब्दस्य पुण्यरूपं प्रयोजनम् इति एकः अर्थः बोध्यार्थः इति। अनर्थकः इत्युक्ते बोध्यार्थः नास्ति इत्यर्थः। अनर्थकं किमपि नास्ति इत्यत्र तावत् निष्प्रयोजनं किमपि नास्ति इत्यर्थः। अवगतं? वृद्धिसूत्रस्थे वर्णेनाप्यनर्थकेन न भवितव्यं वर्णेन अपि अनर्थकेन न भवितव्यम् इत्युक्ते त्वमेव अन्यत्र अनर्थकः शब्दः इति प्रत्याख्यासि। अत्र तावत् अनर्थकः कोऽपि नास्ति। तत्र यत्र प्रत्याख्यानं तत्र अर्थशब्दस्य बोध्यार्थः, यत्र प्रत्याख्यानविषयः कोऽपि नास्ति इत्यत्र अर्थशब्देन धर्मरूपः सर्वोऽपि सार्थकः इत्यत्र सप्रयोजनः इत्यर्थः। भाष्यग्रन्थे अनर्थकत्वं बोध्यार्थराहित्यरूपमिति न निष्प्रयोजनत्वरूप अनर्थक्येन निष्प्रयोजनत्वरूप अनर्थक्येन तत्र तत्र प्रत्याख्यानपरभाष्य असङ्गतिः। इदानीं पार्த்துக்கோ अन्वयम् अत एव सोऽयम् अक्षरसमाम्नायः पुष्पितः फलितः चन्द्रतारकवत् प्रतिमण्डितः ब्रह्मराशिः इति भाष्यम् उपादाय उक्तम्। अक्षरसमाम्नायः पुष्पितः फलितः चन्द्रतारकवत् प्रतिमण्डितः ब्रह्मराशिः भाष्यम् उपादाय भर्तृहरिः यथैवेदम् अव्युच्छिन्नं चन्द्रतारकादि एवम् अस्याक्षरसमाम्नायस्य न कश्चिदाधुनिकः कर्ता अस्ति एवमेव वेदपारम्पर्येण स्मर्यमाणः इति। तस्य अर्थः कः? यथैवेदम् अव्युच्छन्नं चन्द्रतारकादि तावत् प्रतिकल्पं तदेव चन्द्रतारकादिकं विद्यते। विच्छिन्नरहिततया तदेव स एव चन्द्रः तदेव तारकं यथा अस्ति एवम् अक्षरसमाम्नायः अपि तथैव अस्ति। इत्युक्ते नूतनः कश्चन अक्षरसमाम्नाय अस्मिन् कल्पे अहं करोमि इति कोऽपि कर्ता नास्ति इत्यर्थः। यथैवेदम् अव्युच्छिन्नं चन्द्रतारकादि एवम् अस्याक्षरसमाम्नायस्य न कश्चिदाधुनिकः कर्ता अस्ति एवमेव वेदं पारम्पर्येण स्मर्यमाणः। अयमपि वेदः यथा वा स्मर्यते तद्वत् अयमपि ब्रह्मराशिः स्मर्यते इति। आधुनिकः कोऽपि कर्ता नास्ति इति आगच्छति। आधुनिकः अत्र न कश्चित् आधुनिकः कर्ता इत्युक्ते शरीरी कोऽपि कर्ता नास्ति। पुष्पितं ब्रह्मराशिः पुष्पितः इत्युक्ते पुष्पितत्वं तन्मूलकशब्दशास्त्रद्वारा एवञ्च
माहेश्वरसूत्राणि मूलत्वेन आधारीकृत्य शब्दशास्त्रम् आगतं किल तदेव किमिति पुष्पितं ब्रह्मराशिः माहेश्वरसूत्रगणः पुष्पितः शास्त्रद्वारा शब्दशास्त्रद्वारा शब्दशास्त्रद्वारा यः शब्दः साधुशब्दः निष्पन्नः तस्य प्रयोगः क्रियते किल प्रयोगद्वारा अयमेव ब्रह्मराशिः फलितः ब्रह्मराशिः पुष्पितः फलितः इति उच्यते किल शास्त्रद्वारा पुष्पितः अस्ति प्रयोगद्वारा फलितः अस्ति शब्दप्रयोगेन च फलितत्वम् उक्तं चैतत् चतुर्दशसूत्रव्याख्यायां नन्दिकेश्वरकृतकाशिकायाम् इति अन्यत् अत्र किमपि असङ्गतमिति विद्यते तद् एकवारं पश्यतु नन्दिकेश्वरकृतकाशी